कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणान् ब्रह्मणस्पत आन शृण्वन्तु दीपिसीदसादनम् श्रीमहागणपतये नमः। प्रणो देवी सरस्वती वाजिर्भिर्वाजिनीवती धीनामवित्र्यवत् वाग्देव्यै नमः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीते अथ प्रथमोऽध्यायः अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समावेतायुयुत्सवः मम काः पाण्डवश्चैव किमकुर्वत सञ्जयः। Mahodaya, Samaveta is not there. Samaveta and slow. Recite slowly with confidence. Recite once more. धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मम काः पाण्डवश्चैव किमकुर्वत सञ्जय। Mamaka, no mamaka. It's okay. Now go ahead. Slowly, that is what I am saying. सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरमहेश्वासः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः। Kindly note that it is Atra Shura. Go ahead. धृतकेतुश्चिकितानः दृष्टकेतुश्चिकितानः चेकितानः महोदय दृष्टकेतुश्चिकितानः काशीराजश्च वीर्यवान् पुनर्जित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः। One second, Mahadaya. No, see how I am going to recite. Dhru is Mahaprana. Drishtaketush. Drishtaketushchekitanaha. Kashirajascha Viryavan. Purujit Kunti Bhojascha. Again, Bho is Mahaprana. Purujit Kunti Bhojascha. Shaibhyascha Narapungavaha. Shaibhyash, then cha, Shaibhyashcha. Recite the same thing. Drishtaketushchekitanaha. Chekitana, che is dirgha. Yeah. Drishtaketushchekitanaha. Kashirajascha Viryavan. Punarjit Kunti Bhojascha. Punarjit is not there. Again, I recite and you see. Kashirajascha is not there. Kashirajascha Viryavan. Drishtaketush. First you pronounce Drishtaketush, then Chekitanaha. So you will get it. Drishtaketush Chekitanaha. Kashirajascha is not there. Kashirajascha Viryavan. Then coming to the second line, Purujit. Not Puru, you said something. Purujit Kunti Bhojascha. Purujit Kunti Bhojascha. Shaibhyascha Narapungavaha. Start. दृष्टुकेतश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः. Go ahead, but again you said Kashirajascha. Whenever you get something you are having doubts, you just circle it so that you will understand that I have to be extremely careful in this one. Okay, go ahead. Okay. युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः. सर्व एव महारथाः. सर्व एव महारथाः. Okay. Eva, why
eva. एव Next. अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तमा नायका मम सैन्यस्य सन्न्यार्थं तान् ब्रवीमते Bravimite, bravimite, and then Okay. you should not drag that Dvijottama like that. Go ahead. भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामविकर्णश्च सोमदत्तिस्तथैव च Don't And drag the unless it is Dirgha, you should not drag anything. Samitinjayaha tathaiva cha. It is only tathaiva cha. Samitinjayaha. So go ahead. अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः Visharadaha. विशारदः Visharadaha is not there. Sha- Visha. Sharada. Okay. Shall I repeat the sloka again? Yeah. And in between Nana, Shastra and Praharana, you add one small dvitvam per half per. अन्ये च बहुवः शूरा Bahava Shura. Bahuva is not. अन्ये च बहुवः शूराः मदर्थे त्यक्तजीवितः नाना Jivitaha. त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः Go ahead. अपर्याप्तं तदस्माकं फलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां फलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागवस्थितः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि Kindly repeat the first line. अयनेषु च सर्वेषु यथा भागमवस्थितः Stithaha. स्थिताः Yeah, that's what I Go ahead with the 12th one. तस्य सञ्जनयनं हर्षं कुरुवृद्धः पितामहः सिंहनादौ विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्काश्च भैर्यश्च प्रणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तुमलोऽभवत् ततः शैतैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खं प्रदद्मतुः Divyau Shankau. Shankau. दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः प्रौढ्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषामणिपुष्पकौ Sughosha is not there. Sughosha Mani Pushpakau. Sughoshamanipushpakau. Yes, go is But Dirgha. yes, Sughosha Mani Pushpakau. Shai, where is the Dirgha Mahodaya? Sughosha. Okay. Ananta Vijayam Raja Kunti Putro Yudhishthiraha Nakulas Sahadevascha Sughoshamani Pushpakau काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकीश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खान् दद्मो पृथक् पृथक्
सघोषधास्त्रराष्ट्राणां हृदयानि व्यदरायत् नभश्च पृथिवीं चैव तुमलो व्यनुनादयन् Mahodaya, kindly recite the only first line. सुघोषधार्तराष्ट्राणां हृदयानि व्यदरायत् Vyadharayat. First you pronounce Vya. व्यधारयत् sorry okay Next. अथो व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमाह ऋषिकेशं तदा वाक्यम् इदमः महीपते Madhu, Mahodaya, wait. Rishikesham is there or केशन् Rishikeshan Rishi, she is Dirga. okay Rishikeshan tada vakyam idamahamahi ऋषिकेशं तदा Rishi, वाक्यम् she is, yeah. ऋषिकेशं तदा वाक्यम् इदमः महीपते Idamaha is not there. Idamaha mahipate. इदमः okay ऋषिकेशं तदा वाक्यम् इदमः महीपते Don't drag the ha. Idamaha mahipate. इदमः महीपते Continue. अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युताम् You are not supposed to drag that. Me, chuta. Chuta is not, ta is not dirga. No, Senayor. me chuta. But you are saying me, chuta. See how I recite. Senayorubhayor madhe ratham sthapayamichyuta. That's all. Michyuta. Okay. अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युता That's all. यावदेता निरीक्षेऽहं योद्धुमाकामान् व्यवस्थितान् कैमर्यसह योद्धव्यम् अस्मिन् रणसमुद्यमे Once more you recite the whole shloka. See here. Yavadetani. You have to see each and every word, Mahodaya. Niriksheham yodhukamanavasthitan kairmaya sahayodhavyam asmin ranasamudyame. यावदेता निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे उत्तमम्. योत्समानानवेक्षेऽहं या एतेऽत्र समागतः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः Samagataः. Ta is dirgha. That's all. okay Yotsamananaveksheham manana. You have to put a comma. Yotsamananave. That means after manana you can take a pause. Not too big a bit. It's a small. okay योत्समानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः प्रियचिकीर्षवः Next. Go next. संजय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्चैतान् समवेतान् कुरुनिति Uttamam Mahodaya.
but Bhishma, Drona, and Pramukataha, you have to add one small dvitvam, and nothing is wrong. And Uvacha Partha is not there. Uvacha Partha, that's all. There is a difference between Dhirga Swara and Hrasva Swara. Okay. So Partha, that's all. Continue. Next. Uvacha Partha. Shall I repeat the same? No. Go ahead. Tatra Pashyasthithan Partha. Start from the beginning and see whether it is Dhirga and Hrasva. Tatra Pashyasthithan Partha. Tatra Pashyasthithan Partha. Partha is not there. Please note, Partha is not there. Partha. Tatra Pashyasthithan Partha. Pitrunata Pitamahan. Acharyan Matulan Bhatrun. Putran Pautran Sukimstatam. Shashuran Suhudaishchaiva. Senayorubayorapi. Tansimikshasya Kaunteya. Sarvan Bandhunavastitan. Krupaya Paraya Vishtaha. Wait a second, Mahodaya. Okay. Shvashura, you are going too fast. So as a result, you will miss out some words and then you will tend to make mistake when pronouncing. Shvashuran, Su is first, Hridaschaiva. Shvashuran, Suhridaschaiva. Say, Chaiva is not there. Shvashuran, Suhridaschaiva. Senayorubhayorapi. That's all. Tan Samikshya. Samikshya and Sa Yoga join. Tan Samikshya Sa Kaunteyaha Sarvan Bandhuna Vastitan. Repeat that one. Okay. Shashuran Suhudaishchaiva Senayorubayorapi Tan Samikshya Sa Kaunteyaha Sarvan Bandhuna Vastitan. Bandhuna is not there. Bandhuna. Yeah, Sarvan Bandhuna Vastitan. Krupaya Paraya Vishtaha Vishiddhannidhamabravit. Vishiddhannidhamabravit. Dirgha. Vishiddhannidhamabravit. Go ahead. Arjuna Uvacha Društvevam Sajanam Krishna Yuyutsam Samupastitam Sidhanti Mama Ghatrani Mukhancha Parishusyati Vepatascha Sharire Me Romaharshascha Jayate Ghandivam Sramsate Hastastakshaiva Paridhavyate Nacha Shoknamya Vastatum Brahmati Vacha Me Manaha. Mahodaya said, Gandivam Sramsate Hastat. Ta is Dirga. Tvakchaiva. Chaiva Paridahyate. Coming to the second line. Nacha Shaknomya. There you have to put a comma. That means I have to stop there and continue. Not stop means it's not continuous. It's a one word. Nacha Shaknomya Vastatum Bhramati Vacha Me Manaha. Recite slowly, Mahodaya. Okay. Gandivam Sramsate Hasta Kaiva Paridahyate Nacha Shaknomya Vastatum Brahmati Vacha Me Manaha. Continue. Nimittani Cha Pashyami Vipiritani Keshava Nacha Shreyo No Pashyami Hatva Sajana Mahave.
न काङ्क्षे विजयन् कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वाम् येषामर्त्यकाङ्क्षितान् येषामर्त्यकाङ्क्षितन्नः राज्यं भोगसुखानि च त इमेव स्थिता युद्धे प्राणांस्तत्त्वा धनानि च महोदय wait see येषामर्थे काङ्क्षितन्नः राज्यं भोगा सुखानि च you have to see your mahapranas as well as your dirgha rasva ta ime ta and ime together ta ime and yes mark you can drag little ta ime vasthita yuddhe pranam tyaktva pranam त्यक्त्वा प्राणां त्यक्त्वा धनानि च say once more येषामर्त्यकाङ्क्षितान्नः काङ्क्षितान् is not there काङ्क्षितन्नः येषामर्त्यकाङ्क्षितन्नः राज्यं भोगा सुखानि च ते इमेव स्थिता ते is not there ta ime sorry त इमेव स्थिता युद्धे प्राणांस्त्यक्त्वा धनानि च आचार्यः पितरः पुत्रः तथैव च पितामहः मातुला श्वशुराः पौत्राः शालः सम्बन्धिनस्तथा now see mahodaya I told you acharya is not there acharya pitarah putraha putraha is not there putraha tathaiva cha pitamaha if the visarga comes in the end of the line you have to pronounce that pitamaha matula shvashurah pautraha शाला संबंधिनस्तथा आचार्यः पितरेः पुत्राः पितरे is not there पितरः पुत्राः sorry आचार्यः पितरः पुत्राः तथैव च पितामहः मातुलः श्वशुराः पौत्राः शाला सम्बन्धिनस्तथा go ahead एतान् हन्तुमिच्छामि गतोऽपि मधुसूदनम् अपि त्रैलोक्यराजस्य हेतो किन्न मही कृते एतान्न एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतुः किन्नु मही कृते एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किन्नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दनां पापमेवाश्रयेतस्मान् sorry I'll repeat निहत्य धार्तराष्ट्रान् का निहत्य धार्तराष्ट्रान्नः निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दनां पापमेवाश्रयेदस्मान् हत्वैतानुतायिनः महत्वैतानाततायिनः you have to see the words yeah correct sorry so I have some problem with that okay I'll repeat निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दनां पापमेव श्रयेदस्मान् हत्वैतानाततायिनः
Go ahead. तस्मान् हर्व वयं हन्तुं धार्तराष्ट्रं स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव. Mahodaya, I told you Madhava, Madhava. Janardana, Madhusudana. You see the last word, then pronounce, and see Okay. this first line. Kindly recite only the first line. तस्मान् हर्य वयं हन्तुं. Tasmanarha, Yeah. Tasman, Oh. arha, that is like that. Tasmanarha. तस्मान्नार्ह वयं हन्तुं धार्तराष्ट्रं स्वबान्धवान् स्वजनं. Dhartarashtraन् swabhandhavan. तस्मान्नार्ह वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् I'm watching स्वजनं. Dhartra is not there. Dharta. Dha, Ra and Tha. Dhartra धार्तराष्ट्रान्. is not. Dharta. धार्तराष्ट्रान्. Dhartra is not there. Tra is not there. Dhartarashtran sabandhavan. धार्तराष्ट्रान्. धार्तराष्ट्रान्. ओके. तस्मान् हर्य वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव. यद्येपेते न पश्यन्ति लोभोपहते चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपज्यद्भिर्जनार्दन. Mahodaya, kindly recite the second line. कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन. Prapashyadbhir janardana. प्रपश्यद्भिर्. ओके. कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन. Continue. कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोभिभवत्युताम् अधर्माभिभवात् कृष्णा प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु आर्ष्णेय जायते वर्णसङ्करः संकरो नरकायैव कुलघ्नानं ककुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियः. Mahodaya, कुलघ्नानां कुलस्य च patanti pitaro hesham. He and sha. Repeat that. Okay. Repeat that one. संकरो नरकायैव कुलघ्नानं कुलस्य च. Kulagnanang is not there. Kulagnanang nanang. Sorry. संकरो नरकायैव कुलघ्नानां कुलस्य च. Kulasya cha. कुलस्य च. Don't get scared. Kulasya cha. संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियः. क्रियाः. Okay. Shall I continue? Yeah. Repeat the sloka. No. Go ahead. दोषरहितैः कुलघ्नानां वर्णसंकारकारकैः उत्स्याधन्ते जातिधर्माः कुलधर्माश्च शाश्वताः. Dosharetaiः is not there. Doshairetaiः kulagnanam varna sankara. We would say sankara something you said. Varna sankara karakaiः उत्साद्यन्ते जाति धर्माः कुलधर्माश्च शाश्वताः.
दोषैरहितै कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। Next. उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासः भवतीत्यानुशुश्रुमा। भवतीत्यनुशुश्रुमा। नरके नियतौ वासः भवतीत्यानुशुश्रुमा। Tyanu is not there. Bhavatityanu भवतीत्योनुशुश्रुमा। Tyanu. Bhavatityanu. भवतीत्यनुशुश्रुमा। अहो बत महत् पापं कर्तुव्यवस्थिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यतः। मुद्यताः। हन्तुं स्वजनमुद्यताः। यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्ररणे हन्युः तन्मे क्षेमतरं भवेत्। Mahodaya, you are reciting so well. You have to recite slowly. Yadi mama pratikaram. No. Between mama and pratikara, you put half dvitvam of pa. Yadi mama pratikaram ashastram shastrapanayah dhartarashtrarane hanyoho तन्मे क्षेमतरं भवेत्. Repeat. यदि मामः प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्ररणे हन्युः तन्मे क्षेमतरं भवेत्। उत्तमं महोदय. संजय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। Uttama Mahodaya, but don't feel bad, but we have to explain what you are saying. In the end, you should first identify the letters which are Hrisva, which are Dirgha, and then when this comes cluster, please note that. Okay? Thank you, Mahodaya. धन्यवाद गुरुजी. Please come to one again, Mahodaya. Jayanti Nagarajan Bhagini. Namaste Bhagini. Shubhodaya Bhagini. Suprabhadam Bhagini. So you are going to recite slowly with confidence. All the best. Okay, Bhagini. Thank you, Bhagini. Om Shri Paramatmane Namaha. Srimad Bhagavad Gita Atha Prathamodhyayah Arjuna Vishada Yogaha Dhritarashtra Uvacha Dharmakshetre Kurukshetre Samavetaayuyutsavah Mamakaः पाण्डवाश्चैव किमकुर्वत सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढन् दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मों व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः
भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तम नायका मम सैन्यस्य सन्यार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रकरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमे तेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्ष्यन्तो भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दध्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथो व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते
अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रा पश्य स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संश्रते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः Bagini, kindly recite the first line. First line. गाण्डीवं संश्रते हस्तात् Samsrate is not there. Sram, you said samsra. It is sramsat. Sra. First is sra. First one श्रम Hmm. श्रंसते वा ओके Yeah. गाण्डीवं श्रंसते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे One second, न Bagini. One second. Viparitani. It should not be too much. It's only, the dirgha should be only 2 matrakalas. So, and then here you see, Shreyonu Pashyami, there they have put one S mark. So you can drag more. And the same way, in somewhere in other, the swan, there were 2 S's. So you can drag more. So see to it that you will not Pashyami, Viparitani lo, Viparitani Keshava. Take little less time. ओके निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः
राज्यं भोगा सुखानि च तयिमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अभित्रैलोक्यराज्यस्य हेतोः किन्नु महीकृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदगक्रियाः Bhagini, दोषै kindly repeat the second one. Daga is not there. Lupta pindo daka kriyaha. Kindly repeat the पतन्ति second. पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुम अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराशारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। Uttamam Bhagini. Only thing is, you have to see to it that you will not drag too much the Okay, Bhagini. dirghas. Okay, See,
somewhere. Narake, you have taken Okay. too much. So, Okay. Narake niyatam vasaha, you have taken you. Otherwise, Okay. uttamam. Okay. Uttamam. All the धन्यवाद best. भगिनी. Menaka Sharvanan Bagini, Shubhodaya, Suprabhatam. Recite slowly, and after each Yes, sloka, Mataji. you stop one. Don't talk, just stop. Stop. If there are any corrections, I will do then and there. Thank you, Mataji. Start, Bagini. Namaste ji. Hare Krishna. Om Shri Paramatmane Namaga Atha Pradamodhyayaga Arjuna Vishada Yogaga Bagini, one Dhritarashtra second. Namaga is not there. Namaha. You have to use maha. Otherwise, it gives some different meaning. Namaga, namaha. So make sure that you will recite slowly with confidence. Okay, Mataji. Thank you. The one-to-one, the session is only to make you all perfect. That's all. So we have to point out each mistake so that you are coming directly with me. So Namaga is there. Om Shri, start from now. Om Shri Paramatmane Namaha. Your Namaha. Namaga is different. Om Shri Paramatmane Namaha Atha Pradamodhyayaha Arjuna Vishada Yogaha. What you are reading? Srimad Bhagavad Gita. We have told you in the class also. That you are reading Bhagavad Gita. Simply you are going Atha Pratamodhyaya what? Ramayana or Mahabharata? You are reading Bhagavad Gita. Yes. Go. Now Dhritarashtra Uvacha. Dhritarashtra Uvacha Dharmakshetre Kurukshetre Samaveda Mamakaः Pandavaश्चैव किमकुर्वत Sanjaya Uvacha दृष्ट्वा तु पाण्डवानीकम् व्यूढन्तुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमगन्तिं च मुं व्यूढान् द्रुपदपुत्रेण एव शिष्येन धीमता तव शिष्येण धीमता अत्र शूरा मगेश्वासाः भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च मगारथः दृष्टकेतुश्च कीतानग चेकितानः चे is दीर्घ दृष्टकेतुश्चेकितानग काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः. Bagini, you are reciting so well. See whether it is dirgha is there or not. Drishtaketush chekitanaha. I'm just dividing the word and I'm helping you. Drishtaketush chekitanaha. Combine it. Drishtaketush chekitanaha. Kashi is not there. Kashirajascha Viryavan. Repeat only the first line. Okay. Drishtaketuश्चेकितानग काशीराजश्च No, again Kashi. Why Kashi? She is not Dirgha. Kashirajascha Viryavan.
I will try one more time, Mata. Sorry. दृष्टकेतुश्चैकितानघ काशीराजश्च वीर्यवान्. You put a circle there and then go ahead. Okay, shloka number 6. Kashi is not there. काशीराजश्च वीर्यवान्. I will try, Mata. No, go to the 6th one because we are having the times is there. Yeah, 6th one. Yeah, 6th one only I am going. I put it a mark when I'm reciting. I will make sure that this is not a dirgham. This युधा मनुश्च विक्रान्तः उद्धवौश्चाश्च वीर्यवान् सौभद्रौ द्रौपदेयाश्च सर्व एव महारथाः. You recited so well except the Yudha Manyuscha. Say only that one. Yudha Manyuscha Vikravantah. Manyuscha. Enough. अस्माकन्तु विशिष्टाये तानि बोद्विजोतम तानि बोधद्विजोतम नायका मम सैन्यस्य संज्ञार्थन्तान् ब्रवीमि ते. Go ahead. भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च भगवशुराः मदर्थे त्यक्तजीविताः नानाशस्त्रपगरणाः सर्वे युद्ध विशारदाः. The whole thing came out very well. Shuraha, you said. That's the only thing. Go ahead. अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं विदमे तेषां बलं भीष्माभिरक्षितं. See there, Bhalam. What is there? Bhishma is there? Sorry, Balam Bhimabhirakshitam. Ayaneshu cha sarveshu yathamagama vastitaha Bhishmamevabhirakshantu bhavantas sarvayevahi. Bhagini, you are in the dark. Are you in the dark? You put it, switch on the lights. Yeah. Sorry, ma'am. Sorry. तस्य सञ्जनयन् हर्षं कुरुवृत्तः पितामहः सिंहनादौ विनद्योचैः सङ्गन्दद्मौ प्रतापवान्. See, in this also you recited so well. Pitamaha, Pitamagaga is not there. Sankan is not there. Only the Shankarasha. Go ahead. ततः शङ्काश्च वीर्यश्च पाणवानक गोमुखाः सगसैवाभ्यहन्यन्त सशब्दस्तुमुलोऽभवत्. ततः श्वेतैर्हयैर्युक्ते महितस्यन्तने स्थितौ माधव पांडवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः. Now you made only one mistake in this. Mahati. That's all. Go ahead. Yeah. पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जय पौण्ड्रं दद्मौ मगाशङ्कं भीमकर्मा वृकोदरः. आनंद विजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुल सकदेवश्च सुघोष मणिपुष्पकौ. Kunti Putro, just see whether Dirgha Hraswa.
reciting so well. Go ahead with the next one. You are reciting very well, Bhagini. Thank you, Mata. This is not because of yourself. No. We have not done it. काश्यश्च परमेश्वासः शिखण्डी च मगारः दृष्टद्युम्नो विराडश्च सात्यकिश्चापराजितः द्रुपदौ द्रौपदेयाश्च सर्वेषः पृथिवीपते सौभद्रश्च महाबाहुः शङ्कान् दद्मुः पृथक् पृथक्. Bhagini, Sarvesha is there or Sarvashaha? Sarvashaha. Drupado Draupadeyascha Sarvashah. सर्वशः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते. Uttama. Go ahead. सघोषोदातराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्. Uttamam, but between Hridayani and Vedarayat, put one small dvitam of half. Go ahead. अथो व्यवस्थितान् दृष्ट्वा दादराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमागमहीपते. अर्जुन उवाच. Don't say idamaga. Idamaha. ऋषिकेशं तदा वाक्यम् इदमाह महीपते. अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत. यावदेतानि वीक्षेऽहं योद्धुकामानवस्थितान् कर्मया सगयोद्धव्यम् अस्मिन् रणसमुद्यमे. You are going to recite only the second line. Kairmaya sahayodhavyam asmin ranasamudyame. Kairmaya sagayodhavyam अस्मिन् रणसमुद्यमे. योत्स्यमानान् वेक्षेऽहं ययेतेऽत्र समागताः दादराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः. Kirshavaga, no. कीर्षवः. Yes, go ahead. संजय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्. भीष्मद्रोण प्रमुगतः सर्वेषां च महीक्षिताम्. उवाच पार्थ पश्यैतान् समवेदान् कुरुनिति. Samavetan, Vedan, no. And then Bhishma, Drona and Pramukataha, you put one small dvitvam. Samavetan Kuruniti. Go ahead. Okay. तत्रार्पश्य स्थितान् पार्थक पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् स्वगृधश्चैव सेनयोरुभयोरपि. तान् स वीक्षस्य कौन्तेयः
सर्वान् बन्धूनवस्थितान् कृपया Suhradastaiva. परया Bagini. Only that word. Suhradastaiva. श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि Sa. Saraswati आंसपि sa. Saraswati sa. Senayorubhayorapi. Only that line. सेनयोरुभयोरपि Go ahead. तान् स वीक्षस्य कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्तिदमब्रवीत् Vishidannida. विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपयुश्च शरीरे मे रोमहर्षश्च जायते. Bagini, you're going to recite the same. Wait. Sidanti is not there. Sidanti mama gatrani mukhancha parishushyati vepathuscha sharire me romaharshascha jayate. Repeat. दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं No, I asked you to recite only the 29th one. 29th, okay. सीदन्ति मम गात्राणि Sidanti is not there. Sidanti, that's all. सीदन्ति मम गात्राणि. You are making, you are seeing T is also dirgha. T is not dirgha. C is dirgha. सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते. Uttamam, go ahead. गाण्डीवं संस्रते हस्तात्. Wait. Gandivam samsrate is not there. Sramsate. संशते. संसते. गाण्डीवं संसते हस्तात् व्यक्चैव परिदग्यते. त्वक्चैव. Yes. गाण्डीवं संसते हस्तात् त्वक्चैव परिदग्यते न च शक्नोऽव्यवस्थातुं भ्रमतीव च मे मनः. No, manaha. Uttama, go ahead. निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि अत्वा स्वजनमागवे. So nicely you recited. Nimittani cha. Ni is not dirgha. Nimittani cha pashyami. That's all. Go ahead. Shloka number 22. नकाङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राजेन गोविन्द किं भोगैर्जीवितेन वा. येषामर्थे काङ्क्षितन्नग राज्यं भोगा सुखानि च तहि मेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च. आचार्यः पितरः पुत्राः तथैव च पितामहाः मातुला श्वशुराः पौत्राः शालसम्बन्धिनस्तथा. See, you recited so well. Shalas. Shala is dirgha. That's all.
Go ahead. Okay. Etan han etan nagantumichami naknopi madhusudana api Nathopi is trailo not there. Gnatopi. natop nathopi Gnatopi. Gnatopi. natopi etan nagantumichami natopi madhusudana api trailokya rajasya etan kinnu mahīkrute Hetoh kim nu mahi krute. etho kinnu mahīkrute. Go ahead. Mother, can you tell me one time that only we have to say nathopi, not igno, that ik should be silent. Gna, ga and na. Ka, gha, ganga is, but here it is Yeah. big gha. Ka, gha. Yeah. Another gha. Gha. Gnatopi. Yes. Nathopi, okay. Next one. Nihatya dada See, rashtranaga. nihatya is there or not? You just- निगत्य दात राष्ट्रान्नग का प्रीति जनार्दन पापमेवाश्रये तस्मान् अद्वैतानाथ तायिनग तस्मान्नारा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथम् अत्वा सुखिनः स्याम माधव. Uttamam Bhagini, Dharta Rashtra'n only is the one. Dhardha Rashtra'n you don't say. Because of your pronunciation, it looks like that. Dharta. Ta. Next. धार्तराष्ट्रौ यद्यप्येतेन पश्यन्ति लभोपगतचेतसः लोभोपहतचेतसः. लोभोपगतचेतसः कुलक्ष्य कृतं दोषं मित्रद्रोहे च पातकम्. Only the second line you are going to recite. Wait. Kulakshaya kritan dosham. Only the second line you are going to do it. Because you are reciting so well. One mistake you are doing in one shloka. Only one mistake will be there. No, sorry. I am helping you out. Yeah. Kulakshya kritan dosham. Kulakshaya kritan dosham. Kulakshaya kritan dosham. Correct. कथन्नज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्ष्य कृतं दोषं प्रपश्यन्ति वीर्जनार्दन. Wait. You are going to listen to my recitation and you are going to do only the second line. Kulakshaya kritan dosham. Kulakshaya kritan dosham. Prapashyadbhirjanardana. Prapashyadbhirjanardana. Kulakshya kritan dosham. Don't go fast. Kulakshaya. Kulakshaya kritan dosham. Prapashyanbhirjanardana. Prapashyadbhirjanardana. Kulakshya kritan dosham. Prapashyadbhirjanardana. The same way Kulakshaya also you should not go too far. Now next. Fast you are going. 40th one. Kulakshe pranashyanti. Here also. Kulakshe is not there. Bhagini. Kulakshaye. Kulakshaye pranashyanti. Kuladharma sanatanaha. Dharme nashte kulang krishnam. Adharmo bhimavatyuta. Adharmo bhi
भवत्युत भवत्युत sorry अधर्मोऽभिभवत्युत अधर्धर्मोऽभिभवत्युत once more अधर्धर्मोऽभिभवत्युत अधर्मोऽभिभवत्युत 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 उत्तमं go ahead अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः त्रिषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः go ahead शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो येषां पिण्डोदकक्रियाः पिण्डोदक is not there पिण्डोदक पिण्डोदकक्रियाः go ahead दोषैरेथैः कुलज्ञानं वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः beginning you are going to recite only the first line doshairetaiः kulagnana nana word that is the only word you made a mistake okay दोषैरेथैः कुलज्ञानां वर्णशङ्करकारकैः varnasankara not shankara it is sankara वर्णशङ्करकारकैः go ahead with 44 उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासग भवतीत्यनुशुश्रुम go ahead अहो बत मगत् पापं कर्तुं व्यवस्थिता वयं यद्राज्य सुखलोभेन अन्तं स्वजनमुद्यताः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् Uttama Bhagini, Yadi is not Dirgha, Yadi, that's all. Uttama. Munde. Go ahead. Sanjaya uvacha evamuktva Arjuna sanke rathopastha upavishat visrujya sasharam chapam shoka sanvigna manasaga Shoka sanvigna manasaha शोक संविघ्न मानसः संविघ्न शोक संविघ्न मानसः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषादयोगो नाम प्रथमोऽध्यायः Only first line I will help you out and the rest are all correct. Om Tat Saditi Srimad Bhagavad Gita Su, not Shu. Upanishatsu. Su. You say that one once more. Om Tat Saditi Srimad Bhagavad Gita Su
उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। उत्तमं भगिनि, उत्तमम्। आल् द बेस्ट्। धन्यवादः। धन्यवादः भगिनि, थैंक यू सो मच। Yeah.